जनुपुरकिरीतकुन्दलविभूषितावयवशोभिनीं कारणेश वरमौलिकोटिपरिकल्पमानपदपीटिकां कालकालफनिपाशभानदनुरङ्कुशामरुणमे पालभूतिलकलोचनां मनसि भावयामि परदेवताम् गन्धसार गनसार चारुणवनागवल्लिरसवासिनीं सान्ध्यरागमधुराधराबरण सुन्दरान सुचिस्मितां मन्त्रराय ममलभालचन्द्रकृतशेखरीम् इन्दिरारमनसोदरीं मनसि भावया परदेवताम् स्मेरचारुमुखमण्डलम् विमलगण्डलम् विमनिकुण्डलम् हारदाम भारधीरुतनुमध्यमाम् वीरगर्वहरनूपुरम् विविधकारणेशवरपीटिकाम् मारवैरिसहचारिणीम् मनसि भावयामि परदेवताम् भूरिभारदर कुण्डलीन्द्रमणि बद्ध भुवलयपीटिकाम् वारि राशिमणि वलय वहिनि मण्डलशरीरिणीं वारि सारवहकुण्डलाङ्गगनशेखरिञ्च परमात्मिकाम् चारुचन्द्ररविलोचनं मनसि भावयामि परदेवताम् कुण्डल त्रिविधकोनमण्डलविहार शण्डल पुण्डरीकमुकमेदिनीं तरुणचण्डभानुतटिदुज्ज्वलां मण्डलेन्दुपरिवाहितामृततरङ्गिनी मरुणरूपिणीं मण्डलान्तमनिदीपिकां मनसि भावयामि परदेवतां वारनाननमयूरवाहमुकदाहवारणपयोधराम् चारणादिसुरसुन्दरी चिकुरशेखरी कृतपादाम्बुजम् कारणाधिपतिपञ्चक प्रकृतिकारण प्रथममातृकाम् वारणान्तसुखपारणं मनसि भावयामि परदेवताम् पद्मकान्तिपदपानि पल्लवपयोधराननसरोरुहाम् पद्मरागमनिमे कलावलयनी कलावलयिनी पद्मसम्भव सदा शिवान्तमय पञ्चरत्नपदपीटिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् आगमा प्रणवपीटिकामलवर्णमङ्गलशरीरिणीम् आगमायवशोभिमखिलवेदसारकृतशेखरीं मूलमन्त्रमुखमण्डलामुदितनादबिन्दुनव यौवनं मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवतां कालिकातिमिरकुन्तलान्तगनभृङ्गमङ्गलविराजिनीं चूल शिकरमालिका वलय मल्लिकासुरभिसौरभां कालिकामधुरगण्डमण्डलमनोहराननसरोरुहां कालिकामकिल नाय मनसि भावयामि नित्यमेव नियमेव जल्पताम् भुक्तिमुक्तिफलदामभीष्टदां शङ्करेण रचितां सधा जपेत् नाम रत्ननवरत्नमालिकाम् इति श्रीनवरत्नमालिकास्तोत्रम् सम्पूर्णम्